ओम श्री परमात्मने नमः। अथ पंचदशोऽध्याय। श्री भगवानुवाच ऊर्ध्वमूलमध्यशाखा मस्ततं प्राहुरवयम् छन्दांसि यस्य पन्नानि यस्तं वेदस वेदवित् अधोऽसवृद्धं प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधस्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मानुषलोके न रूपमसेय ततप्यो लभ्यते नान्तो च नार्दी न संप्रतिष्ठा अस्मात्तथमेन सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गतव्यं यस्मिन् गता न निवर्तन्ति भूयो तमेव चाद्यं पुरुषं प्रपद्ये जत प्रवृत्ति प्रसुता पुराणी निर्मोहमोहाजितसङ्गदोषा अधात्मनित्य विनिर्भूतकामा द्वन्द्वैर्विमुक्त सुखदुःखसङ्गे गच्छन्तमूढा पदमं वयं तत् गच्छन्तमूढा पदमं वयं तत् गच्छन्तमूढा पदमं वयं तत् न तद्भासते सूर्य न स शङ्कनपावक यद्गत्वा न निवर्तन्ते तद्धमं परमं ममहं ममेवांश जीवलोके जीवभूत सनातन मनुष्यष्टानि इन्द्रियाणि प्रकृतिस्थानि कस्यति शरीरं जदपात्मति जजापुत्क्रमादि स्परः गृहीतं तानि सञ्जाति वायुर्गन्धानि वासयेत् श्रोत्रं च स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनोश्चायं विषयानुपसेवते उत्क्रामते चित्तं वापि भोजनं वा गुणान्वितं विमूढानान् पश्यन्ति ज्ञानचक्षुषौ जतन्तो जोगिनां शयनं पश्यन्ति तनवस्थितं जतन्तो प्रकृतं तैनं नयन पश्यन्त्येतसो यदादित्यं गतं तेज जगद्भासयति खिलिं जचन्द्रमसि ज्योताग्निं ततेज विधिमामकं गामाविश्वचौतानि धारयामहो दश पुष्पमिंशोषधि सर्व समभूत्परसात्मकः अहं विश्वं नरभूत्वा प्राणिनां देहमाश्रितः प्राण अपानं समायुक्तं पश्यमानं चतुर्विधं सर्वस्य चाहं हृदसन्निविष्टौ मतश्रुतिज्ञानमपहनं च वेदेस्य सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेव चाहं दविमां पुरुषलोके क्षरचाक्षर एव च क्षर सर्वाणि भूतानि कुटस्थं क्षर उच्यते उत्तमं पुरुषस्त्यानं परमं तन्तुदाहृतौ ज्योलकं त्रयमवश्यं विवर्त वय ईश्वरः यस्मात् क्षरमदितहमङ्क्षरदपि चोत्तमम् अतस्मिन् लोको वेदस्य प्रथितः पुरुषोत्तमं जो मामेव समुढा जानाति पुरुषोत्तमं सो सर्वे वदन्ति मां सर्वभावेन भारत इति गृहीतं शास्त्रमिदं मुक्तं मया नघ एतद्बुधबुद्धिमान् कृतस्य भारत। ओम तत्सदिति भगवद्गीता उपनिषदि ब्रह्मविद्या योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम 15 अध्याय।